नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। भारतराष्ट्ररूप्यकमूल्यं दृढीकर्तुं केन्द्रसर्वकारेण केन्द्रवित्तालयसङ्घेन च प्रख्यापितनिर्णयाः लक्ष्यं प्राप्स्यन्ति इति तज्ञाः वदन्ति। एतद्द्वारा 50,000 कोटि डॉलर रूप्यकाणि विदेशनिक्षेपान् आकर्षयितुं सहायकरं भविष्यतीति धनकार्यविदग्धाः प्रवदन्ति। पश्चिमेष्या युद्धसङ्घर्षे सञ्जाते वित्तमान्द्यस्य पश्चात्तले एषः निर्णयः क्षीणां वित्तव्यवस्थां तरणं कर्तुं शक्यते। एप्रिल् मासात् प्रभृति सर्वकारनिक्षेपेषु विदेशवित्तकार्यस्थापनैः क्रियमाणानां निक्षेपाणां कृतेषु करह्रासं च अधीतदिने केन्द्रवित्तालयसङ्घः RBI प्रख्यापयति स्म। केरळराज्यमुख्यमन्त्रिणं श्री BD सतीशन् महोदयं सन्ददर्श इति भाजपा दल केरळराज्य अध्यक्षः विधानसभा अङ्गश्च श्री राजीव चन्द्रशेखर स्वस्य सामूहिकमाध्यमद्वारा निवेदयति स्म। सौहृदसम्मेलनस्य चित्राणि सः सामूहिकमाध्यमद्वारा संविभक्तवान्। केरळीयानां क्षेम ऐश्वर्यप्रदायाः निर्णयाः सर्वात्मना पोषयिष्यति इति च सः प्रास्तौत्। यदि जनविरुद्धनिर्णयान् करिष्यति चेत् तर्हि सुशक्तं विरोधं करिष्यति इति च सः प्रस्तौति स्म। धन्यवादः।